ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम उभयं शृण्वच्च न इन्द्रो अर्वागिदं वचाः सत्राच्या मघवासोमपीतये धिया शविष्ठ आगमत तं हि स्वराजं वृषभं तमोजसे धिषणे निष्टतक्षतुः उतोपमानां प्रथमो निषेदसि सोमकामं हि ते मनाः आवृषस्व पुरो वसो सुतस्येन्द्रान्धसः विद्माहित्वा हरिवः पृत्सुसा सहिमदृष्टं चिद्दधृष्वणिम् अप्रामि सत्यमघवन्तथेदसदिन्द्रक्रत्वा यथा वशाः सनेमवाजन्तव शिप्रिन्नवसा मक्षुचिद्यन्तो अद्रिवः शग्ध्यो ऊषुषचेपत इन्द्रविश्वाभिरोतिभिः भगन्न हित्वा यशसं वसुविदमनुशूरचरामसे पौरो अश्वस्य पुरकृद्गवामस्युत्सो देवहिरण्ययाः न किर्हिदानं परिमर्धिषत्वे यद्यद्यामि तदा भरा त्वं ह्येहि चेरवे विदा भगं वसुत्तये उद्वा आवृषस्वमघवन्गविष्टय उदिन्द्राश्वमिष्टये त्वं पुरो सहस्राणि शतानि च यूथादानाय मंहसे आपुरन्दरं चकृमविप्रवचस इन्द्रं गायन्तो वसे अविप्रो वा यदविधद्विप्रो ओवेन्द्रते वचाः सप्रममन्दत्वा याशतक्रतो प्राचा आमन्यो अहं सना उग्रवा आहुर्मृक्षकृत्वा आपुरन्दरो यदि मे शृणवद्धवं वसूयवो वसुपतिं शतक्रतं स्तोमैरिन्द्रं हवामहे न पापासो मनामहे नारा आयासो न जह्लवः यदिन्विन्द्रं वृषणं स च आसुते सखा आयं कृणवा आमहे उग्रं युयुज्मपृतनासु सा सहि मृणका आतिमदा आभ्यं वेदा आभ्रमं चित्सनिता रथितमो वाजिनं यमिदो नशत यत इन्द्रभया आमहे ततो नो अभयं कृधे मघवञ्छग्दितवतन्न ऊतिभिर्विद्विषो विमृदो ओजहे त्वं हि राधस्पतेराधसो महःक्षयस्यासि विधतः तन्त्वा वयं मघवन्निन्द्रगिर्वणः सुतावन्तो हवामहे इन्द्रस्पळुतवृत्रः परस्पानो वरेण्यः स नो रक्षिषच्चरमं स मध्यमं स पश्चात्पातु नः पुरः त्वन्नः पश्चादधरादुत्तरात् पुर इन्द्रनिपा आहि विश्वताः आरे अस्मत्कृणुहि दैव्यं भयमारे हेतिरदेवीः अद्याद्याश्वश्व इन्द्रत्रास्वपरे च नः विश्वा च नो जरितॄन् सत्पते अहादिवा नक्तं च रक्षिषः प्रभङ्गे शूरो मघवा तु विमघः सम्मिश्लो वीर्यायकम् उभाते बाहो वृषणा शतक्रतो निया वज्रं मिमिक्षतोः ॐ शान्तिः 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 हरिः ॐ।